श्रीगणेशाय नमः। अथ श्री राधाकृष्णाष्टक स्तोत्रम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं
किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमालासुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमालासुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे
राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं
वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं
गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं
दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं
प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं
राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमालासुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं श्रीराधाकृष्णार्पणमस्तु। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरतासुधासिन्धुं दीनबन्धुं दयाकरं सौरीकूलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमालासुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम् अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं शुभगं राधिका कृष्णं किशोरवयसंयुतं असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रम् युगमाङ्घ्रिभक्तिसम्प्रदं राधा सर्वेश्वराद्येन शरणान्तेन निर्मितं
श्रीराधाकृष्णार्पणमस्तु।